ಜಯಾಸಸ್ತಿ ಶ್ರೀಮದ್ ಅಭಿನವ ಚಾರುಕೀರ್ತಿ ಭಟ್ಟಾರಕ ಪಟ್ಟಾಚಾರ್ಯವರ್ಯ ಮಹಾಸ್ವಾಮೀಜಿವರ ನಾಮಧೇಯಾಣಾಂ ತಪೋರಾಜ್ಯಾಭಿಧಿ ಆಹಾರ ಭಯ ಭೈಷಜ್ಯ ಶಾಸ್ತ್ರದಾನ ದತ್ತಾನಾಂ ಕಂಡಸ್ಫಟಿತ ಜೀರ್ಣ ಜಿನಚೈತ್ಯ ಚೈತ್ಯಾಲಯೋ ಧಾರಣೈಕಧೀರಾಣಾಂ ಸಮ್ಯಕ್ತ್ವಾದನೇಕ ಗುಣಾಲಂಕೃತ ಋಷ್ಯಾವಕ ಶಾವಕ ಶಾವಕೀನಾಂ ಕ್ಷತ್ರಿಯಧರ್ಮಾನುರಾಗ್ಯಂ ಪರಮ ಪೂಜ್ಯ उपस्थित आचार्य श्री दक्षिण पथ वर्धमान सागर जी महाराज नामधेयाणां तस्य समस्त चतुस्संगस्य समस्त त्यागी समूहस्य परमपूज्य श्रीमद् अभिनव चारुकीर्ति पंडिताचार्यवर्य भट्टारಕ ಪಟ್ಟಾಚಾರ್ಯವರ್ಯ ಮಹಾಸ್ವಾಮೀಜಿಯವರ ನಾಮಧೇಯಾಣಾಂ ಗೋಷ್ಠಿ ಕೊಟ್ಟಂಥ ಸಮಸ್ತ ಶಾವಕ ಶಾವಕಿ ಭವ್ಯ ಜನಾನಾಂ ಮನೋಹರ್ ನಗರ ನಿವಾಸಿನಃ ಸತ್ಯೇಂದ್ರ ಕುಮಾರ್ ಜೈನ್ ನಾಮಧೇಯಾಣಾಂ ಶ್ರೀ ಧೀಶೇಂದ್ರ ಜೈನ್ ಕುಮಾರ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಮೀರತ್ ನಗರ ನಿವಾಸಿನಃ ಶ್ರೀ ಮೋಹಿತ್ ಜೈನ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಗಾಂಧಿನಗರ ನಿವಾಸಿನಃ ಲೈರೇಶ್ ಸೋನಾ ಭಜನ್ಲಾಲ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಮುಂಬೈ ನಗರ ನಿವಾಸಿನಃ ಲೇಟ್ ಶ್ರೀ ಅಂಜನ್ಲಿ ಮನೋಜ್ ಮೀರಾತ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಜಬಲ್ಪುರ್ ನಗರ ನಿವಾಸಿನಃ ಶ್ರೀ ಅವಿರಾಜ್ ಮನಶ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಮೀರತ್ ನಗರ ನಿವಾಸಿನಃ ಸುಭಾಷ್ ಜೈನ್ ಸನ್ ಆಫ್ ವಿಜಯ್ ಜೈನ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ತ್ರಿಶೇಖರ ನಗರ ನಿವಾಸಿನಃ ಪಾರ್ಶ್ವನಾಥ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಮುಂಬೈ ನಗರ ನಿವಾಸಿನಃ ಅಶ್ವರ ಜೈನ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಸಾಗರ್ ನಗರ ನಿವಾಸಿನಃ ಶ್ರೀ ಸುಜಯ್ ಬೆಂಗಳೂರು ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ನ್ಯೂ ದೆಹಲಿ ನಗರ ನಿವಾಸಿನಃ ಮಯಾಂಕ ಜೈನ್ ನಾಮಧೇಯಾಣ ಅನುಷಾ ಜೈನ್ ನಾಮಧೇಯಾಣಾಂ ನಯನ ಜೈನ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ ಪರಮಪೂಜ್ಯ ಮುನಿಶ್ರೀ ಸಂಪೂಜ್ಯ ಸಾಗರ್ ಮಹಾರಾಜ್ ಜಿ ಆರಿಕಾ ಸುಪ್ರತ್ಮತಿ ಮಾತಾಜಿಯವರ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಚತುಸ್ಸಂಗಸ್ಯ ಶಾಂತಿಲಾಲ್ ಜಿ ಮುಕೇಶ್ ನಿತಿನ್ ತನ್ಮಯ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಕುಟುಂಬವರ್ಗಾಣಾಂ उत्तर प्रदेश राज्य निवासिनः सत्येंद्र कुमार नामधेयाणाम अमित नामधेयाणाम निमित नामधेयाणाम नेहा नामधेयाणाम सुमिता जैन नामधेयाणाम इशिका जैन नामधेयाणाम पियू जैन नामधेयाणाम नाहिषा जैन नामधेयाणाम अन्वी नामधेयाणाम निर्वरा नामधेयाणाम अविशा जैन नामधेयाणाम अंकिता जैन नामधेयाणाम विवान जैन नामधेयाणाम क्यान जैन नामधेयाणाम तस्य समस्त कुटुंबवर्गाणां कैशल्य नामधेयाणां सारिका नामधेयाणां तस्य समस्त कुटुंबवर्गाणां प्रदीप नामधेयाणां नीलिमा नामधेयाणां महत्वानी नामधेयाणां सुधीर नामधेयाणां अजय नामधेयाणां सार्थक नामधेयाणां अद्विता जैन नामधेयाणां तस् फिरोजाबाद नगर निवासिनः तस्य समस्त कुटुंबवर्गाणां मम अस्माकं ಐಷಾರುಧಿ ಪುನರುದ್ಧಿ ನಿಮಿತ್ತವಾಗಿ ಆದಿತ್ಯಾದಿ ಗ್ರಹದೋಷ ನಿವಾರಣವಾಗಿ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಾರ್ಥವಾಗಿ ಮೋಕ್ಷ ಕಲ್ಯಾಣ ಪ್ರಾಪ್ತಾರ್ಥವಾಗಿ ಶ್ರೀಮದ್ ಬಾಹುಬಲಿ ಪರಮಜಿನದೇವರಿಗೆ ಪಾದ ಪೂಜಾ ಮಹೋತ್ಸವಂ ಕರಿಷ್ಯೈಹಿ. ಅಮಿತ್ ಸಾಗರ್ ಮಹಾರಾಜ್ ನಾಮಧೇಯಾಣಾಂ ತಸ್ಯ ಚತುಸ್ಸಂಗಸ್ಯ ತಸ್ಯ ಪರಿವಾರಸ್ಯ ಐಷಾರುದ್ಧಿ ಪುನರುದ್ಧಿ ನಿಮಿತ್ತವಾಗಿ ಆದಿತ್ಯಾದಿ ಗ್ರಹದೋಷ ನಿವಾರಣವಾಗಿ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಾರ್ಥವಾಗಿ ಮೋಕ್ಷ ಕಲ್ಯಾಣ ಪ್ರಾಪ್ತಾರ್ಥವಾಗಿ ಶ್ರೀಮದ್ ಬಾಹುಬಲಿ ಪರಮಜಿನೇಶ್ವರರಿಗೆ ನಿತ್ಯ ಪಾದ ಪೂಜಾ ಮಹೋತ್ಸವಂ ಕರಿಷ್ಯೈಹಿ. ಸಾವಧಾನಾಂ ಭವಂತು. ಪೂರ್ಣಾಂತಂ ಮಹಾಭಿಷೇಕ್ತಂ ವಯಮುದ್ಧರಾಮಃ ಇತಿ ಕಳಶೋದ್ಧಾರಣಂ. ನಿರ್ಜಿತ ಮಹತ್ವಾಕಾಶಮಿತ್ಯಾಭಾಸಂ ವಿಸಂಚತಿ ಶಂಕಕೈಃ अच्छाचैरपि शीतलै सुमधुरै तीर्थोपनीतजलैः शान्त्यापादितवारिमूर्तिमनघं देवं जिनं स्नापये. त्वं निर्जितमहत्वाकाशमित्याभासं विसंचति शङ्ककैः अच्छाचैरपि शीतलैः सुमधुरैः तीर्थोपनीतजलैः शान्त्यापादितवारिमूर्तिमनघं मत्वेति तं स्नपयति क्षीराम्बुराशिद्रव्यम् यद्भावितशङ्कनैर्बहुशुभैः क्षीरैर्जिनं स्नापये. क्षीराभाशतनं सुमेरुशिखरं क्षीराभिषेकाप्तये. ॐ ह्रीं श्रीं क्लीं ऐं नमं शस्त्रैलोक्य स्वामी नमः. दिव्या क्षीराभिषेकं करोमि स्वाहा. देवस्य सेवाकृतैः मत्वेति तं स्नपयति क्षीराम्बुराशिद्रव्यम् इत्युद्भावितशङ्कनैर्बहुशुभैः क्षीरैजिनं स्नापये क्षीराभाशतनं सुमेरुशिखरं क्षीराभिषेकाप्तये। ॐ ह्रीं श्रीं क्लीं ऐं परमंशस्त्रैलोक्यस्वामि नमः। दिव्या क्षीराभिषेकं करोमि स्वाहा। शीतलैः पुण्ड्रेक्षुप्रभवैरसैश्च मधुरैः सन्तुष्टिपुष्टिप्रदैः मोचाद्युद्गपलौघप्रभूतैः सुस्वादुसौरभकैः नित्यानन्दरसैकतृप्तत्महदेवं तारां स्नापये। निसाक्षतानावधूल्यचूर्णैः शालीयचूर्णैः हरिचन्दनाद्रैर्ध्वर्तये जिनं स्नापये। निसाक्षतानावधूल्यचूर्णैः शालीयचूर्णैः हरिचन्दनाद्रैर्ध्वर्तये जिनं स्नापये। बृहत्कुम्भीयगन्धम्बसां सौरभ्यारुतचञ्चरीकनिश्चैः पङ्कापनदोक्षमं स्वादुष्मुष्गोपदृतं जिनं स्नापये। मध्यस्थापितचारुभूषित बृहत्कुम्भीयगन्धम्बसां सौरभ्यारुतचञ्चरीकनिश्चैः पङ्कापनदोक्षमं स्वामुद्घोषयतीव शक्तिमभितो भव्यात्मनां भूरिणाः केसर्याभिषेकं करोमि स्वाहा। क्लीं ऐं रमंशस्त्रैलोक्यस्वामि नमः। दिव्या केसर्याभिषेकं करोमि स्वाहा। अमृते अमृतोद्भवे अमृतवर्षिणि अमृतं श्रावय श्रावय सं सं क्लीं क्लीं ब्लूं ब्लूं द्रां द्रां द्रीं द्रीं द्रावि द्राव्य नमो अर्हते भगवते श्रीमते हंसस्त्रैलोक्यस्वामि नमः। श्वेतछत्रत्रय स्थापनं करोमि स्वाहा। दिव्यध्वनिश्चामरदुदुम्बिरातपत्रं सत्प्रार्थहारिणि मकुलमालोत्पल्लक मालती चम्पकानां कुमदकुवदरकोद्यतिका केतकीनां जिनचरणं पुरस्ताञ्जलिं पामिः। सिद्धाणं नमो ऐर्याणं नमो वज्रायणं नमो लोये सौवसाहोणं श्रीखण्डोद्भवकर्दमैः सुरुचुरैः कर्पूरचूर्णैः मिश्रैः सम्मिश्रैरतिगन्धिभिनदनदिकासारकूपादिभिः पातोभिः परिपूरितेन कल्मषैनार्थं तत्स्थितानात्मानां शान्त्यर्थं महाशान्तिमन्त्रं पठनैर्देवं जिनं स्थापये। ॐ काश्मीरा गुरुमलयादिक्षोधद्रव्यमिश्रनिर्णयित स्वर्णरेणुयामान कञ्जकिञ्जल्क पुञ्जपिञ्जरैतर्विजितविलासिने विलोललोचना जलजनीरज परिपूरितैः परिपूरिता सकल जगद्ग्राण विवर बन्धुर सौगन्धैः अन्धीकृता लिबिरश्चित हेमकुम्भं सन्धारितैर्विजित दीपदानगन्धैः बन्धुप्रभवभृतां हतगातिबन्धं गन्धोदकै जिनपतिं स्नापयामि शान्तैः। ॐ ह्रीं श्रीं क्लीं अयं अरहं वां मां हां सां तां पं वं बं मं मं हं हं सं सं तं तं पं पं जं जं जिं जिं क्षिं क्षिं द्रां द्रां द्रीं द्रीं द्रावि द्राव्य परमपूज्य आचार्य श्री वर्धमान सागर जी महाराज नामदेशाणां तस्य चतुसंगस्य परमपूज्य मुनिश्री संपूज्य सागर माताजी नामदेशाणां तस्य सत्संगस्य परमपूज्य आरिका संप्रक्षमति माताजी नामदेशाणां तस्य चतुस्संगस्य परमपूज्य श्रीमद् अभिनव चारुकीर्ति भट्टारक पट्टाचार्यवर्य महास्वामीजीवरनामदेशाणां गोष्ठिकोट्टंत समस्त शावका शावकी भव्यजनानां मुंबई नगर निवासिनः शांतिलाल जी मुकेश नितिन तन्मय नामदेशाणां तस्य समस्त कुटुंबवर्गाणां उत्तर प्रदेश जिल्ला नगर निवासिनः सत्येंद्र कुमार जैन नामदेशाणां अमित नामदेशाणां निमित नामदेशाणां नेहा नामदेशाणां सुविता नामदेशाणां इशिका नामदेशाणां पियू नामदेशाणां नाहिषा नामदेशाणां अन्वी नामदेशाणां निर्वरा नामदेशाणां अविशा नामदेशाणां अंकिता नामदेशाणां विवान नामदेशाणां। देशाणां क्यान्नाम देशाणां तस्य समस्त कुटुम्बवर्गाणां कैलाशनाम देशाणां सारिकानाम देशाणां तस्य समस्त कुटुम्बवर्गाणां प्रदीप नाम देशाणां नीलमा नाम देशाणां महत्ता नाम देशाणां वाणी नाम देशाणां सुधीर नाम देशाणां अजय नाम देशाणां सार्थक नाम देशाणां अद्वित नाम जैन नाम देशाणां तस्य समस्त कुटुम्बवर्गाणां मम अस्माकम् उपस्थित समस्त श्रावका श्रावकी भव्यजनानां पापं कंड कंड हन हन दह दह पच पच पाचय पचय कुट कुट शीघ्र शीघ्र अर्हं जं वं वहः पहः अहः क्षां क्षीं क्षों क्षे क्षो क्षौव क्षं क्षहः क्षीं रां ह्रीं रूं ह्रें प्रों प्रवं रं रहः ह्रीं द्रां द्रां द्रीं द्रीं द्रावे द्राव्य नमः अरते भगवते श्रीमते परम पूज्य समस्त त्यागी समूहस्य भट्टारक भट्टाचार्यवर्य महास्वामीजीवरनामदेशाणां गोष्ठिकोट्टंत समस्त श्रावका श्रावकी भव्यजनानां श्रीरस्तो सिद्धिरस्तो वृद्धिरस्तो तुष्टिरस्तो पुष्टिरस्तो शांतिरस्तो कांतिरस्तो कल्याणमस्तो स्वाहा। ओम नमो अर्हते भगवते श्रीमते श्रीमद् ऋषभादि महति महावीर वर्धमान पर्यंतर चतुर्विंशति तीर्थंकराणां श्रीमद् बाहुबली परमजिनदेवाय श्रीमद् पार्श्वतीर्थंकराय रत्नत्रय अलंकृताय दिव्य तेजोमूर्तिये नमः। प्रभामंडलमंडिताय द्वादशगणप्रवेष्टिताय शुक्लध्यानाय पवित्राय स्वयंभुवे सिद्धाय बुद्धाय अनंत संसार चक्र प्रमर्दनाय अनंत ज्ञानाय अनंत दर्शनाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय सत्य ज्ञानाय सत्य भ्रमणे धरणेन्द्र पणामंडल मंडिताय उपसर्ग विनाशनाय घाति कर्मक्षयंकराय अजराय अमराय अभवाय परम पूज्य आचार्य श्री वर्धमान सागर जी महाराज नाम देशाणां तस्य चतुसंगस्य परम पूज्य मुनिश्री संपूज्य सागर महाराज नाम देशाणां तस्य चतुसंगस्य आरिका संप्रक्षमति माताजी नाम देशाणां तस्य समस्त चतुसंगस्य परम पूज्य श्रीमद् अभिनव चारुकीर्ति भट्टारक पट्टाचार्य वर्य महास्वामीजीवर नाम देशाणां गोष्ठिकोटंत समस्त श्रावका श्रावकी भव्यजनानां मुंबई नगर निवासिनः शांतिलाल जी नाम देशाणां मुकेश नाम देशाणां नितिन नाम देशाणां तन्मयी नाम देशाणां तस्य समस्त कुटुंबवर्गाणां सत्येंद्र कुमार नाम देशाणां अमित नाम देशाणां निमित नाम देशाणां नेहा नाम देशाणां सुमीशा नाम देशाणां इशिका नाम देशाणां पियू नाम देशाणां नाहिशा नाम देशाणां अन्वी नाम देशाणां निर्वरा नाम देशाणां अविश नाम देशाणां अंकिता नाम देशाणां विवान नाम देशाणां क्यान नाम देशाणां तस्य समस्त कुटुंबवर्गाणां उत्तर प्रदेश नगर निवासिना कैलाश सारिका नाम देशाणां तस्य समस्त कुटुंबवर्गाणां प्रदीप नाम देशाणां नीलम नाम देशाणां महत् नाम देशाणां वाणी नाम देशाणां सुधीर नाम देशाणां अजय नाम देशाणां सार्थक नाम देशाणां अद्विता जैन नाम देशाणां तस्य समस्त कुटुंबवर्गाणां मम अस्माकम् अपमृत्युं चिन्द चिन्दा बिन्द बिन्द हन्तकामं चिन्चिन्दा बिन्द बिन्द बलिकामं चिन्चिन्दा बिन्द बिन्द क्रोधं चिन्चिन्दा बिन्द बिन्द पापं चिन्चिन्दा बिन्द बिन्द वैरं चिन्चिन्दा बिन्द बिन्द वायुधारणं चिन्चिन्दा बिन्द बिन्द अग्निभयं चिन्चिन्दा बिन्द बिन्द सर्वशत्रुभयं चिन्चिन्दा बिन्द बिन्द सर्वोपसर्गं चिन्चिन्दा बिन्द बिन्द सर्वविघ्नं चिन्चिन्दा बिन्द बिन्द सर्वराजभयं चिन्चिन्दा बिन्द बिन्द सर्वचोरभयं चिन्चिन्दा बिन्द बिन्द सर्वदुष्टभयं चिन्चिन्दा बिन्द बिन्द सर्वसर्पभयं चिन्चिन्दा बिन्द बिन्द सर्वग्रहभयं चिन्चिन्दा बिन्द बिन्द सर्वाश्वमारिं चिन्चिन्दा बिन्द बिन्द सर्वगजमारिं चिन्चिन्दा बिन्द बिन्द सर्वगोमारिं चिन्चिन्दा बिन्द बिन्द सर्वमहिष्यमारिं चिन्चिन्दा बिन्द बिन्द सर्ववाहनमारिं चिन्चिन्दा बिन्द बिन्द सर्वाक्षिरोगं चिन्चिन्दा बिन्द बिन्द सर्वकुक्षिरोगं चिन्चिन्दा बिन्द बिन्द सर्वशिरोरोगं चिन्चिन्दा बिन्द बिन्द सर्व उदररोगं चिन्चिन्दा बिन्द बिन्द सर्व हृदयरोगं चिन्चिन्दा बिन्द बिन्द सर्व कुष्ठरोगं चिन्चिन्दा बिन्द बिन्द सर्व क्षयरोगं चिन्चिन्दा बिन्द बिन्द सर्वरोगं चिन्चिन्दा बिन्द बिन्द सर्वाजमारिं चिन्चिन्दा बिन्द बिन्द सर्वगुल्ममारिं चिन्चिन्दा बिन्द बिन्द सर्वसस्यमारिं चिन्चिन्दा बिन्द बिन्द सर्वलतामारिं चिन्चिन्दा बिन्द बिन्द सर्वपुष्पमारिं चिन्चिन्दा बिन्द बिन्द सर्वधान्यमारिं चिन्चिन्दा बिन्द बिन्द सर्वफलमारिं चिन्चिन्दा बिन्द। బింద బింద సర్వ బీజమారిం చించింద బింద బింద సర్వ లతామారిం చించింద బింద బింద సర్వ పుష్పమారిం చించింద బింద బింద సర్వ వృక్షమారిం చించింద బింద బింద సర్వ విషమారిం చించింద బింద బింద సర్వ రాష్ట్రమారిం చించింద బింద బింద సర్వ దేశమారిం చించింద బింద బింద సర్వ క్రూర రోగ భయ వేతాళ శాకిని డాకిని భయం చించింద బింద బింద సర్వ వేదనీయం చించింద బింద బింద సర్వ మోహనీయం చించింద బింద బింద సర్వోపస్మారం చించింద బింద బింద సర్వ దుర్భగం చించింద బింద బింద ఓం సుదర్శన మహారాజ చక్ర విక్రమ సత్వ తేజ బల శౌర్య వీర్య వశం కురు సర్వజనానందం కురు సర్వ గోకులానందం కురు సర్వ గ్రామ నగర కేడ కవర్డ మండప పుత్తన ద్రోణాముఖ జనానందం కురు హన హన దహ దహ పచ పచ పాచే పచ కుట కుట శీఘ్ర శీఘ్ర సర్వ వశమానయ హుం ఫట్ స్వాహ. యత్సుఖం త్రిషు లోకేషు వ్యాధి వ్యసనం వర్జితం అభయం క్షేమరారోగ్యం స్వస్తిరస్తు విధేయతే కళ్యాణమస్తు కపిలాభిముఖి సుధాస్తు దీర్ఘాయురస్తు కులగోత్ర సమృద్ధిరస్తు ఆరోగ్యమస్తభిమతార్థమన ప్రాప్తిరస్తు భద్రం తవాస్తు జిన పుంగవ భక్తిరస్తు. ఓం నమో అరతే భగవతే శ్రీమతే శ్రీమద్ శాంతినాథాయ శాంతికరాయ సర్వ పాప ప్రణాశనాయ సర్వ విఘ్నోపద్రవ నివారణాయ సర్వ క్షుద్రోపద్రవ నివారణాయ సర్వ రోగోపసర్గ వినాశనాయ సర్వ అపమృత్యు వినాశనాయ ఓం హ్రాం హ్రీం హ్రూం రేం రోం రౌం రహ స్యావస परम पूज्य आचार्य श्री वर्धमान सागर जी महाराज नामदेशाणां तस्य चतुसंगस्य परम पूज्य मुनि श्री संपूज्य सागर जी महाराज नामदेशाणां तस्य सत्संगस्य हारिका संप्रक्षमति माताजी नामदेशाणां तस्य सत्संगस्य परम पूज्य श्रीमद् अभिनव चारुकीर्ति पंडिताचार्यवर्य महास्वामीजीवर नामदेशाणां गोष्ठिकोट्टंत समस्त शावक शावकी भव्यजनानां श्रीमान शांतिलाल जी नामदेशाणां मुकेश नामदेशाणां नितिन नामदेशाणां तन्मय नामदेशाणां तस्य समस्त कुटुंब वर्गाणां सत्येंद्र कुमार नामदेशाणां अमित नामदेशाणां निमिता नामदेशाणां नेहा नामदेशाणां सुमिता नामदेशाणां इशिका नामदेशाणां पियू नामदेशाणां नाइशा नामदेशाणां अन्वी नामदेशाणां निर्वरा नामदेशाणां अविशा नामदेशाणां अंकिता नामदेशाणां विवान नामदेशाणां क्यान नामदेशाणां तस्य समस्त कुटुंबवर्गाणां कैलास शारिका नामदेशाणां तस्य कुटुंबवर्गाणां जैला नामदेशाणां तस्य कुटुंबवर्गाणां प्रदीप नामदेशाणां नीलमा नामदेशाणां महत्त नामदेशाणां वाणी नामदेशाणां सुधीर नामदेशाणां अजय नामदेशाणां सार्थक नामदेशाणां अद्विता नामदेशाणां तस्य समस्त कुटुंबवर्गाणां उपस्थिता समस्त शावका शावकी भव्यजनानां मम अस्माकं सर्व शांति कांति तुष्टि पुष्टि क्षेम कल्याण स्वायुरारोग्य भवन्तु स्वाहा. संपूजकानां प्रतिपालकानां यतीन्द्र सामान्यतबोधनानां.